वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वती प्रणम्यादौ सर्वकामार्थ सिद्धये सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः मूर्तये नमः। ओम नमः पुरा पुरुषोत्तमाय। ओम सूर्य सोमो यमः काल महाभूतानि पंच च एते शुभ शुभ सह्य कर्मोर्वसाक्ष्यः। ओम विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञया प्रवर्तमानस्य अद्य श्री ब्राह्मणेति प्रारार्धे विष्णुपदे श्रीश्वेतवाराह कल्पे वैवस्वत मन्वन्तरे अष्टाविंशतितमे युगे कलियुगे कलि प्रथम चरणे जम्बूद्वीपे भारतवर्षे भरतखण्डे आर्यावर्तैक देशान्तर्गत अयमुक्त वाराणसी क्षेत्रे आनन्दवने गौरी मुखे त्रिकण्टक विराजिते भागीरथ्याः पश्चिमे दिग्भागे विक्रमशके बौधावतारे प्रभवादि षष्ठी संवत्सरा मध्ये वर्षेऽस्मिन् आनंद नाम संवत्सरे श्री सूर्ये दक्षिणायने उत्तरार्धगोलः वर्षा ऋतुः मासानां मासोत्तमे मासे पुण्यपवित्र मासे श्रावण मासे शुक्लपक्षे शुक्लपक्षीय अद्य नागपञ्चम्यां तिथौ शुक्रवासरान्वितायां शेषेषु ग्रहेषु यथा यथं राशि स्थान स्थितेषु सत्सु एवं ग्रह गुणगण विशेष विशिष्टायां बेलायां सोपुनेथो गोत्रः नाम सर्वाहं गौतम गोत्रस्य उमेशचन्द्र त्रिपाठी सर्वस्य नामकस्य यजमानस्य शरीरे उत्पन्न सर्वरोग व्याधि निवारणार्थं आयु आरोग्य प्राप्त्यर्थं परिवारे सुख समृद्धि प्राप्त्यर्थं गृहे भूत प्रेत प्रेतादि समस्त बाधा दूरीकरणार्थं आरोग्यता पूर्वक समस्त स्थाने विजय प्राप्त्यर्थं श्री बटुक भैरव देवता कृपा प्राप्त्यर्थं पूर्व संकल्पित बटुक भैरव स्तोत्र पाठ एकाधिक पंचशत ब्राह्मणैः सह अहं करिष्यामि। तत्रादौ निर्विघ्नता संसिद्ध्यर्थं गणेशं च पूजनं ब्रह्म पूजनं च बटुक भैरव पूजनं करिष्ये। ओम यज्ञाग्रह